उपसंगम्य राजा वचनम अब्रवीत पश्येतां पांडुपुत्राणां आचार्य महती चमूं व्यूढ़ां द्रुपदपुत्रेण तव शिष्येन धीमता अत्तशूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्चेकितारः काशीराजस्य वीर्यवान् पुरजित कुंती भोजस्य नरपुङ्गवाः युधामन्युश्च विक्रान्तः उत्तमोजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्वैव महारथः अस्माकं तु विशिष्टाय तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च नृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे दत्तजीविताः नानाशस्त्रपर्णा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं दुदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव तस्य सञ्जनयन् हर्षन् कुरु वृद्धपितामहः सिंहनादं विनोद्योच्चै शङ्कां दद्मो प्रतापवान् ततः शङ्कस्य भेयश्च वनवानकगोमुखाः स सेवाभ्यन्यन्त शशब्दस्तु मृभवत् ततः श्वेतेरेयुक्ते मातिसन्दने स्थितो माधव पाण्डवाश्चैव दिव्यो शङ्को प्रदत्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पाण्डरं दद्मो महाशङ्कं भीमकर्मा मृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलसा देवस्य सुघोषो मणिपुष्पकौ काश्यश्च परमेश्वाशा शिखण्डी च महारथा दुष्टदुम्नो विराटस्य सात्यकीश्च पराजिता द्रुपदो द्रौपदेयश्च सर्वशः प्रतिवीपते सौभद्रश्च महाबाहु शङ्कं दद्मो पृथक् सघोषोदार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुम्लो वेणुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपित्वजा रोदेशस्य सम्पादे धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुनवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेजुत यावदेतान्निरीक्षेयं युद्धकामनवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेयं ययेते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रेचिकीषवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये पैत्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां शमीषितां वाचा पार्थ पश्येतान् समवेतान् गुरुनिति तत्र पश्यसि तान् पार्थ पितृन्त पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तत शशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दुष्टमेवं सजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतिश्च शरीरे मे रोमाणस्य जायते गाण्डीवं संसते हस्तात् तच्चैव परिदह्यते न च शज्ञो मे वस्तातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि तेषु
यानी च किमनो राज्येन गोविंदा किम भोगर जीवितेन वा ऐसा मर्देकांक्षितमनो राज्यं भोग सुखानि च तैमे वस्तिता युद्धे प्राणां सत्वा धनानि च आचार्य पितर पुत्र सदैव च पितामहः मातुला श्वशुरा पौत्रा शाल्या संबंधिनस्तदा एतान्नान्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नो मयि कृते नियत्यदर्थरश्चन का प्रीतिस्य जनार्दन पापमेवाश्य एतस्मान् हत्वेतान्नात दायिनः तस्मान्नारवयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् यद्यपेतेन पश्यन्ति लोभोपतचेतसा कुलक्षे कृतं दोषं त्रितोये च पातकं कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितुं कुलक्षे कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षे प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृष्णम् अधर्मोऽपि भवत्यथा अधर्माभिभवात् कृष्ण प्रदुष्यन्ति गुरुस्त्रिया शिशु दुष्टासु वाष्णेय जायते वर्ण शङ्कर शङ्करो नरका एव कुलज्ञानां कुलस्य च पतन्ति पितरो एष लुप्तपिण्डोदकक्रिया दोषरेते कुलज्ञानं वर्णशङ्करकारकैः उत्सद्यन्ते जाति धर्मा कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनु शुश्रुमा अहो पतमात् पापं कर्तुं व्यवस्थिता वयं यद्दाजसुकलोभेन हन्तुं स्वजनमुद्यतः यदि माम प्रतीकारम् अशस्तं शस्तपाणयः धार्तराष्ट्रायदने हन्युस् तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुत्वार्जुनसङ्के रथोपष्टोपाविशत् वैश्वज्यशकरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीता सुपुंसस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमः।